अजामेकां लोहितशुक्लकृष्णां बह्वीः प्रजाः सुजमानां स्वरूपाः अजोच्येवो जुषमाणो शेते जहात्येनां विप्रभोगाम् अजः अन्यः इति वाक्यम्। तत्र श्वेताश्वतर उपनिषत् तत्र एवं श्रूयते अजामेकां लोहितशुक्लकृष्णां बह्वीः प्रजाः सुजमानां स्वरूपाः अजाशब्देन प्रकृतिः उच्यते। सा प्रकृतिः सत्त्वरजस्तमोमयी सजातीयां प्रजां सृजति। अयोह्येकः जुषमाणः अनुशेते। एकः जुषमाणः अजः अन्यः अनुशेते नाम भुङ्क्ते इत्यर्थः। अन्यः अजः भुक्तभोगामिमां जहाति। भुक्तभोगामिमाम् अन्यः मुक्तात्मा जहाति इत्यर्थः। तत्र सन्देहः अस्मिन् मन्त्रे केवला तन्त्रसिद्धा प्रकृतिः अभिधीयते उत ब्रह्मात्मिका इति। तत्र पूर्वपक्षी वदति अस्मिन् मन्त्रे केवलशब्देन अब्रह्मात्मकत्वम् उच्यते। अब्रह्मात्मिका प्रकृतिः अभिधीयते। तत्र अजाम् इत्यनेन प्रकृतेः अकार्यत्वम् उच्यते। अकार्यत्वम् उत्पत्त्यभावः। उत्पत्त्यभावः यतः अत्र उक्तः अतः अब्रह्मात्मिका अजा अत्र ग्राह्या। अजामेकाम् इति अस्याः प्रकृतेः अकार्यस्य श्रवणात्। अपि च बह्वीः प्रजाः सृजमानां स्वरूपाः इति स्वरूपाणां बह्वीनां प्रजानां सृष्टृत्वम् अत्र अवगम्यते। तच्च सृष्टृत्वं ब्रह्माधीनम् इति अत्र किमपि पदं नास्ति। अतः स्वातन्त्र्येणैव सृष्टा स्वातन्त्र्येणैव सृष्टी इयं प्रकृतिः इति ज्ञायते। एवञ्च तत्र उच्यते चमसवत् अविशेषात् इति। नात्र तन्त्रसिद्धा प्रकृतिः अभिधीयते इति पंक्तिरस्ति। इदं वाक्यं शोधनीयमिति भावप्रकाशिका। नात्र तन्त्रसिद्धा प्रकृतिः अभिधीयते इति वाक्यम् अनावश्यकम्। यतः तत्र श्रुतप्रकाशिकायां कापिलतन्त्रसिद्ध प्रक्रिया निरस्यते इति उपक्रमस्थं प्रतिज्ञावाक्यम् अनुषज्यते इति मत्वा हेतुमाह न जायते। यदि अनुषज्यते नात्र तन्त्रसिद्धा प्रकृतिः अभिधीयते इति वाक्यम् अनावश्यकम्। अत एव मया पूर्वमेव उक्तमस्ति कापिलतन्त्रसिद्धा प्रकृत्यादयः निरस्यन्ते इति उपसंहारः। ततः पूर्वम् अत्रापि तन्त्रसिद्धप्रक्रिया निरस्यते इति प्रतिज्ञा। उपक्रमस्थं प्रतिज्ञावाक्यम् अनुषज्यते इति मत्वा हेतुमाह इत्यस्ति। मत्वा इति कुतः उक्तम्? अस्ति इति वक्तव्यं किल। मत्वा इति कुतः इति चेत् अभिमत्य तथा उक्तवान्। अतः तस्मात् पुनः वदामि तस्मात् अब्रह्मात्मकत्वेन कापिलतन्त्रसिद्धाः प्रकृत्यादयः निरस्यन्ते
इत्यनेन सा प्रतिज्ञा तावत् समाप्ता। अतएव अत्र मत्वा इति श्रुतप्रकाशिकायां परन्तु नात्र तन्त्रसिद्धा प्रकृतिः अभिधीयते इति वाक्यं तु अनावश्यकम्। तद् वाक्यं नास्ति इति किल अभिप्रायः। इयं भावप्रकाशिका भाष्ये सिद्धान्ते च चमसवदविशेषादि सूत्रोपादान अनन्तरं नात्र तन्त्रसिद्धा प्रकृतिरभिधीयते इति केषुचित् कोशेषु दृश्यते। तत् अदृष्टश्रुतप्रकाशिकैः पण्डितं मन्यैः प्रक्षिप्तम्। उपक्रमस्थं प्रतिज्ञावाक्यम् अनुषज्यते इति मत्वेति टीकोक्तेरिति द्रष्टव्यम्। वस्तुतस्तु नात्र तन्त्रसिद्धा प्रकृतिरभिधीयते इत्येव प्रतिज्ञा उचिता। न तु प्रकृतिर्निरस्यते इति सूत्रावतारिकायां निरस्यते इत्युक्ति संभवेपि सूत्रार्थकथनदशायां निरस्यते इति प्रतिज्ञाया अयुक्तत्वात् न अनुषङ्गः अपेक्षितः। अतः यथा भाष्यमेव प्रतीमः इत्यस्ति। प्रथमतः तस्य खण्डनं भृचं कृत्वा अनन्तरं यथा भाष्यमेव प्रतीमः इत्युक्तं। नात्र तन्त्रसिद्धा प्रकृतिरभिधीयते इति भाष्यं युज्यते एव इति भावप्रकाशेन लिखितम्। प्रथमतः श्रुतप्रकाशिकाम् अदृष्ट्वा तथा लिखितम् इत्युक्तं। तर्हि किम् अत्र अवशिष्टम् इति चेत् श्रुतप्रकाशिकायाः विषये एतेषाम् अस्वारस्यं प्रदर्श्यते। मत्वा हेतुमाह इति श्रुतप्रकाशिका तु तथा युक्ता नास्ति इति भाति वस्तुतः इति ग्रन्थेन। ज्ञायते वा? तथैव भाति। अन्यः अर्थः कः वक्तुं शक्यते? वस्तुतस्तु इत्यनेन नात्र तन्त्रसिद्धा प्रकृतिरभिधीयते इत्येव प्रतिज्ञा उचिता न तु प्रकृतिर्निरस्यते इति कथनेन मत्वा हेतुमाह इति श्रुतप्रकाशिकायाः उपपादनं कर्तुं न शक्यते इति। अनुषङ्गः नापेक्षितः इति लिखति भावप्रकाशिका। तच्चिन्तनीयम्। तत्र अत्र ब्रूमः सदुक्तौ न वयमिह बहुधा वासितुं किञ्चिदर्हा इत्युक्तं किल। तत्र यथा ग्रन्थं वयम् अर्थं वर्णयामः। न जायते इति अजा इति अजात्वमात्र प्रतिपादनात् तन्त्रसिद्ध अब्रह्मात्मक अजाग्रहणे विशेषा प्रतीतेः न जायते अजा इति अजात्वं प्रतिपाद्यते। तन्त्रसिद्ध अब्रह्मात्मक अजाग्राह्या इत्यत्र विशेषः कः अत्र प्रतीयते? चमसवत् इति अर्वाग्बिलः चमसः ऊर्ध्वबुध्रः इति मन्त्रः। बृहदारण्यके अयं मन्त्रः उपात्तः। तत्र चमि भक्षणे इति धातुः। तत्र प्रसिद्धः चमसः ऊर्ध्वबिलः वर्तते, तिर्यक्बुध्नः वर्तते। अत्र तु अर्वाग्बिलश्चमसः ऊर्ध्वबुध्नः इति कथितं वर्तते। अत्र
चमसः इति शब्दः वर्तते। चमसशब्दप्रतिपादनेन भक्षणसाधनत्वं लभ्यते। तत्र रूपनिष्पत्तिः व्याख्यातृभिः कृता वर्तते। चमि भक्षणे इति धातुः अनन्तरं भक्षणसाधनम् इत्यर्थे चमसः इति रूपनिष्पत्तिः। चमसशब्देन भक्षणसाधनं लभ्यते। तावन्मात्रेण चमसविशेषः कथं प्रतीयते? चमसः इति कथनमात्रेण चमसविशेषः यथा न प्रतीयते तद्वत् यौगिकशब्दानाम् अर्थप्रकरणादिभिर्विना अर्थविशेषनिश्चयः न भवति। अजा इति यौगिकशब्दः अर्थप्रकरणादिकं विना, अर्थो नाम प्रयोजनं, प्रकरणं तु ज्ञायते। आदिशब्देन अन्यानि तात्पर्यग्राहकाणि, तानि विना अर्थविशेषनिश्चयः यौगिकशब्दानां न भवति। तत्र उदाहरणम् उच्यते, इदं तच्छिरः एष हि अर्वाग्विलश्चमस ऊर्ध्वबुध्नः इति वाक्यशेषेण शिरसः चमसत्वनिर्णयः वर्तते। इदं तत् शिरः एष ह्यर्वाग्विलश्चमसः ऊर्ध्वबुध्नः इति वाक्यशेषेण चमसः प्रकृते शिर एव इति लभ्यते। एवञ्च प्रकृतेऽपि अजाशब्दमात्रेण अब्रह्मात्मक अजा इति अजाविशेषः न लभ्यते। अत्र तन्त्रसिद्ध अजाग्रहणहेतवः अर्थप्रकरणादयः न दृश्यन्ते। अपि च स्वातन्त्र्येण स्रष्टृत्वं प्रतीयते इति भवता उक्तम्। बह्वीः प्रजा सृजमानाम् इति स्रष्टृत्वमात्रं प्रतीयते। तत्र ब्रह्मात्मकत्वम् अस्मिन् वाक्ये न कथितमित्येतावता स्वातन्त्र्यं नायाति। अनेन मन्त्रेण अब्रह्मात्मिका अजा नाभिधीयते इत्युक्तम्। तथा च एतावता किम् उक्तम् अनेन सूत्रेण? चमसशब्दः यौगिकशब्दः, यौगिकशब्दस्य चमसशब्दस्य अर्थविशेषनिश्चयः वाक्यशेषेण तत्र क्रियते। तद्वत् प्रकृते तत्र यौगिकशब्दस्य अजाशब्दस्य अब्रह्मात्मक अजारूप अजाविशेषपरत्वं निश्चायकं किञ्चित् विना न भवति। एतत् शब्दमात्रेण न भवति। निश्चायकं किमपि नास्ति इत्यपि कथितं वर्तते। ज्योतिरुपक्रमः तु तथाख्यधीयते एके इति अनन्तरसूत्रम्। ब्रह्मात्मक अजाग्रहणे एव विशेषहेतुः अस्ति। कथं? तु शब्दः अवधारणार्थः ज्योतिरुपक्रमैव एषा अजा। ज्योतिरुपक्रम नाम ब्रह्माधीन सत्ता प्रवृत्त्यादिका इत्यर्थः। ज्योतिः ब्रह्म, ज्योतिः उपक्रमे यस्या सा ज्योतिरुपक्रमा तन्देव ज्योतिषां ज्योतिः अथ एतः परो दिवो ज्योतिर्दीप्यते इति इत्यादि श्रुतिप्रसिद्धेः ज्योतिषशब्दार्थः ब्रह्म। ज्योतिरुपक्रमा ब्रह्म कारणिका इत्यर्थः। तथा हि अधीयते एके नाम तैत्तिरीयकः। यस्मात् अस्याः अजायाः ब्रह्म कारणकत्वम् एके शाखिनः तैत्तिरीयाः अधीयते।
अणोरणीयान् महतो महीयान् आत्मा गुहायां निहितोऽसि जन्तो इति हृदय गुहायाम् उपास्यत्वेन सन्निहितं ब्रह्म अभिधाय सप्त प्राणा प्रभवन्ति तस्मात् इत्यादिना सर्वेषां लोकानां ब्रह्मादीनां च उत्पत्तिं ततः अभिधाय सर्वकारणीभूता अजा ततः उत्पन्ना अभिधीयते अजामेकां दूर्यशुक्रकृष्णां वक्रीं प्रजां जनयन्ति पुंसरूपाम् अजोक्येको जुषमाणो रचेतेजः तेन भुक्तभोगावजो अन्यः इति सर्वस्य ब्रह्म व्यतिरिक्तस्य वस्तुजातस्य ब्रह्मणः एव उत्पत्त्या तदात्मकत्व उपदेशे प्रक्रियमाणे अभिधीयमानत्वात् इति पंक्तिरस्ति। अयम् आशयः अणोरणीयान् महतो वहीयान् आत्मा गुहायां नीतोऽसि जन्तोः इत्यनेन परमात्मनः हृदय गुहावर्तित्वम् उक्तम्, सूक्ष्मत्वम् उक्तम्। अनन्तरं किमर्थं हृदय गुहावर्तित्वेन कथम् इति चेत् हृदय गुहावर्तित्वेन उपासनं कर्तव्यम् इत्युक्तम्। ततः परं सप्तप्राणाः प्रभवन्ति तस्मात् इत्यादिना प्राणः समुद्रः पर्वतः इत्येतेषां ततः ब्रह्मणः उत्पत्तिः उक्ता। सर्वस्य तद्व्यतिरिक्तस्य वस्तुजातस्य तत उत्पत्त्या तदात्मकत्वोपदेशे प्रक्रियमाणे इति ग्रन्थः। प्रथमतः ब्रह्मणः हृदयांतरवर्तित्वेन उपास्यत्वम् उक्त्वा ततः सर्वाणि वस्तूनि ततः निष्क्रान्तानि उत्पन्नानि इत्युक्तम्। तदनन्तरं तदात्मकत्व उपदेशः प्रक्रान्तः। तस्मिन् प्रक्रमणे यथा प्राणादीनां भगवज्जन्यत्वं तथैव बह्वीनां स्वरूपाणां प्रजानां सृष्टि इयम् अजा कर्मवश्येन आत्मना भुज्यमाना अन्येन विदुषा युक्तेन आत्मना त्यज्यमाना च ब्रह्मणः उत्पन्ना ब्रह्मात्मिका अवगन्तव्या इत्यर्थः। तत्र त्यज्यमाना इति पर्यन्तं श्लोके एव वर्तते। तथा उच्यमाना अजा ब्रह्मकारणकत्वेन ब्रह्मात्मिका अवगन्तव्या इत्यर्थः इति। अत्र अस्याः सृष्टिः नोक्ता किल, कथं भवता सृष्टिः उच्यते इति चेत् समिधो यदि तनुनपाते निजति रोजति दशपूर्णमासाभ्यां सुलकामो वजेत इत्यत्र समिधादीनां दशपूर्णमासाङ्गत्वम् उक्तं वा? कुत्र उक्तम्? अनुक्तं चेदपि प्रकरणवशात् दर्शपूर्णमासाङ्गत्वं यथा वयं प्रतीमः तथैव सृष्टिप्रकरण उक्तत्वात् अस्याः अपि प्रकृतेः भगवत्सृज्यत्वं स्वीकर्तव्यमेव इति। अतः वाक्यशेषात् चमसविशेषवत् शाखान्तरीयात् एतत् स्वरूपात् प्रत्यभिज्ञमायमानार्थाद् वाक्यात् नियमिता अजा ब्रह्मात्मिकेति निश्चीयते। एकस्मिन् वाक्ये बहु प्रतिपादिते पश्यन्तु। यथा वाक्यशेषात् चमसविशेषः निर्णीयते, शिरोरूपः चमसविशेषः निर्णीयते, तथैव शाखान्तरीयात् तैत्तिरीयशाखास्थात्
एतत्स्वरूपात् श्वेताश्वतर उपनिषद वाक्य स्वरूपात् अतएव प्रत्यभिज्ञायमानात् प्रत्यभिज्ञायमानार्थात् प्रत्यभिज्ञायमानः अर्थः प्रत्यभिज्ञायमानार्थकत्वम् अतएव वर्तते। प्रत्यभिज्ञायमानार्थकात् अस्माद्वाक्यात् तस्माद्वाक्यात् श्वेताश्वतर उपनिषद वाक्यात् शाखान्तरीयात् यत्स्वरूपात् इत्यस्ति किल। तदनन्तरं व्यधिकरणपञ्चमी स्वरूपात् प्रत्यभिज्ञायमानार्थात् स्वरूपात् प्रत्यभिज्ञायमानार्थात् अस्माद्वाक्यात् नियमिता अजा ब्रह्मात्मिकेति निश्चीयते। अत्र पञ्चम्यन्तद्वयम् अन्ते वर्तते किल, तद् श्वेताश्वतर उपनिषद् वाक्यपरम्। शाखान्तरीयात् एतत्स्वरूपात् इति पञ्चम्यन्तद्वयम् तैत्तिरीयवाक्यपरम् इति मम भाति। इहापि प्रकरणोपक्रमे किं कारणं ब्रह्म इत्यारभ्य ते ध्यानयोगानुगता अपश्यन् देवात्मशक्तिं सुगुणैर्निरूढाम् इति परब्रह्मशक्तिरूपायाः अजायाः अवगते। परब्रह्म शक्तिरूपा अज अवगता वर्तते। ते ध्यानयोगानुगता अपश्यन् देवात्मशक्तिं सुगुणैर्निरूढाम्। सुगुणैः सत्त्वरजस्तमोभिः निरूढाम् देवात्मशक्तिं परब्रह्मशक्तिरूपाम् इमाम् अपश्यन्। अस्मान् मायी सृजति विश्वमेतत् तस्मिंश्चान्यो मायया सन्निरुद्धः इति उपरिष्टादुच्यते। माया शब्देन प्रकृतिः उच्यते। मायां तु प्रकृतिं विद्यात् मायिनं तु महेश्वरम्। यो योनिमधितिष्ठति एकः इत्यस्ति। यः योनिः एकः विश्वयोनिः भगवान्, विश्वस्य उपादानभूतः भगवान् अधितिष्ठति योनिम् कारणभूतां प्रकृतिम् अधितिष्ठति। इदं वाक्यं तु श्रद्धया स्थापनीयम्। अभिन्ननिमित्तोपादानत्वे अत्यन्तम् उपकारकम् इदं वाक्यम्। इदं वाक्यम् अस्माकं सिद्धान्ते एव उपपद्यते। यः योनिः योनिम् अधितिष्ठति। विवर्तवादे तु तथा नास्ति। विवर्तवादे ब्रह्मणः विवर्तोपादानत्वम् उच्यते, प्रकृतेः परिणामोपादानत्वम् उच्यते। अत्र उभयत्रापि अस्मिन् वाक्ये उभयत्रापि स्थलद्वये योनिशब्दः साधारणप्रयुक्तः। विवर्तयोनिः उपपरिणामयोनिः इति न प्रयुक्तम्। एवञ्च तस्या एव प्रतीते नास्मिन् मन्त्रे तन्त्रसिद्धस्वतन्त्रप्रतिपत्तिगन्धः इति। उभयमपि उपादानम्। तत्र तद्वारा भगवान् उपादानमिति ज्ञाप्यते। अस्माकं सिद्धान्तेपि किमुच्यते, परिणामादिसूत्रं वर्तते, अग्रे आगच्छति। तत्र परिणामविशेषात् इति व्याख्यायते भगवता। तत्र किं भवति, साक्षात् परिणामः प्रकृतेः, प्रकृतिद्वारा परिणामः भगवतः। कथं तर्हि ज्योतिरुपक्रमायाः लोहितशुक्लकृष्णरूपायाः अस्याः प्रकृतेः अजात्वम्, अस्याः प्रकृतेः अजात्वं कथं भवति। ज्योतिरुपक्रमात्वम् उच्यते, अजात्वमपि उच्यते। कथं चेत् यदि अजात्वम् उच्यते तर्हि ज्योतिरुपक्रमात्वं कथम् इति चेत् कल्पनोपदेशाच्च मध्वादिवद अविरोधः। कल्पनोपदेशाच्च मध्वादिवद अविरोधः।
प्रसक्ता शंका निवृत्त्यर्थः च शब्दः प्रसक्ता शंका निवृत्त्यर्थः अस्याः प्रकृतेः अजात्वं ज्योतिरुपक्रमात्वं च न निरुच्यते। अस्याः प्रकृतेः अजात्वं ज्योतिरुपक्रमात्वं च न निरुच्यते इति। कथं चेत् कल्पनोपदेशात् कल्पनं वृत्ति सृष्टिः जगत्सृष्ट्युपदेशादित्यर्थः। पश्यतु, प्रकृतेः ज्योतिरुपक्रमात्वं जगत्सृष्ट्युपदेशात् न विरुच्यते। अजात्वं कथं सम्भवति इति प्रश्नः इदानीमपि वर्तते। इदानीमपि वर्तते किल। अतः अत्र कल्पनोपदेशः विलक्षणकल्पनोपदेशः, विलक्षणसृष्ट्युपदेशः। यथा सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयति इति कल्पनं सृष्टिः, अत्रापि अस्मान् मायि सृजते विश्वमेतदिति जगत्सृष्टिः उपदिश्यते। स्वेन अविभक्तात् अस्मात् सूक्ष्मावस्थात् कारणात् मायि सर्वेश्वरः सर्वं जगत् सृजति इत्यर्थः। स्वेन अविभक्तात् अस्मात् सूक्ष्मावस्थात् कारणात्, स्वेन अविभक्तात् अस्मात् सूक्ष्मावस्थात् कारणात् मायाधिष्ठाता परमात्मा सर्वेश्वरः सर्वं जगत् सृजति इत्यर्थः। अनेन कल्पनोपदेशेन अस्याः प्रकृतेः कार्यकारणरूपेण अवस्थाद्वयान्वयः अति अवगम्यते। तत्र किं भवति, ज्योतिरुपक्रमात्वं तु लभ्येत। ज्योतिरुपक्रमातु पुनः मया उच्यते अजात्वं ब्रह्म कारणकत्वम् इति उभयम् अत्र कथं लभ्यते। प्रकृतिः परमात्मना विभक्ता आसीत्, अनन्तरं तां प्रकृतिम् अधिष्ठाय भगवान् सृजति इति कथनेन प्रकृतेः कार्यत्वं कथमागतम्। प्रकृतेः वा अजात्वं कथमागतम् इति चेत् प्रकृतेः अंशद्वयः वर्तते, दशाद्वयः वर्तते, सूक्ष्मावस्था स्थूलावस्था इति। प्रलयवेलायां ब्रह्मतापन्न अविभक्तनामरूपा सूक्ष्मरूपेण अवतिष्ठते। सृष्टिवेलायां तद्भूतसत्त्वादिगुण तु उद्भूतसत्त्वादिगुण सत्त्वादीनाम् उद्भवो जायते, उद्भूतत्वं जायते। विभक्तनामरूप अव्यक्तादिशब्दवाच्या तेजोबन्नादिरूपेण च परिणता लोहित शुक्ल कृष्णाकारा च अवतिष्ठते। अतः कारणावस्था अजा, कार्यावस्था ज्योतिरुपक्रमा, क्लेशः कोऽपि नास्ति। कारणावस्थां मनसि निधाय अजात्वमुक्तम्। मूलप्रकृतेः जन्यत्वं नास्ति किल। कारणावस्था अजा प्रकृतेः, कार्यावस्था वर्तते किल विभक्तनामरूपत्वं। विभक्तनामरूपत्वं तावत् ज्योतिरुपक्रमं वर्तते, अतः न विरोधः। मध्वादिवत् यथा ईश्वरेण आदित्यस्य कारणावस्थायाम् एकस्यैव अवस्थितस्य कार्यावस्थायां ऋग्यजुस्साम अथर्व प्रतिपाद्य कर्म निष्पाद्य रसाश्रयतया वस्वादि देवता भोग्यत्वाय मधुत्वकल्पनम् उदयास्तमयकल्पनं च न विरुच्यते। तदुक्तं मधुविद्यायाम् असौ वा आदित्यो देवमधु इत्यारभ्य अथ ततः ऊर्ध्व उदेत्य नैवोदेत नास्तमेत पंक्तिः अशुद्धा वर्तते। नास्तमेत एकल एव मध्ये स्थाता इत्यन्तेन एकलः एकस्वभावः। अतः अनेन मन्त्रेण ब्रह्मात्मिका अदेव अभिधीयते, न कापिलतन्त्रसिद्धेति सिद्धम् इति ग्रन्थः।
कल्पनोपदेशाच्च मध्वादिवत अविरोधः इति सूत्रव्याख्यानम्। अत्र प्रश्नः आसीत् अजात्वं ज्योतिरुपक्रमात्वञ्च प्रकृतेः कथं सम्भवति। कारणावस्थायां निरुपादानकत्वरूप अजात्वं, कार्यावस्थायां प्रकृतेः ज्योतिरुपक्रमात्वञ्च सम्भवति, अतो न विरोधः इत्युक्तम्। अत्र मध्वादिवत् इत्युक्तम्। ईश्वरः आदित्यस्य मधुत्वं कल्पयति। कथम् इति चेत् ईश्वरस्य सर्वसृष्टत्वं वर्तते। आदित्यस्य उदयः, आदित्यस्य आस्तमनम्, आदित्यस्य मधुत्वम्, एतत् त्रितयमपि भगवता कल्प्यते। परन्तु सः आदित्यः कारणावस्थायाम् एकस्वभावः एव भवति। अयम् आशयः उदय अस्तमय मधुत्वकल्पनानि तदभावश्च आदित्यस्य अवस्थाद्वयेन यथा उपपद्यते तथा अजात्वज्योतिरुपक्रमात्वयोः अवस्थाभेदेन उपपत्तिः इति तत्र श्रुतप्रकाशिका। मूलपङ्क्त्यर्थः एवं वर्तते। आदित्यस्य कारणावस्थायाम् एकस्यैव अवस्थितस्य अयम् आदित्यः एकः एव वर्तते कारणावस्थायाम्। कार्यावस्थायाम् ऋक् यजुः साम अथर्व प्रतिपाद्यानि कर्माणि तत्कर्म निष्पाद्यः रसः, निष्पाद्याः रसाः भवन्ति। रसानाम् आश्रयत्वेन लब्धमधुव्यपदेशः इति पूर्वं भाष्यकारे उक्तम्। तत्र वस्तुवादिदेवता भोग्यत्वाय मधुत्वकृतिः वर्तते। कस्य? आदित्यस्य। असो वा आदित्यः देवमधु। देवमधु नाम देवानां वस्तुवादिदेवानां भोग्यभूतं मधु इत्यर्थः। मधुत्वकल्पनम् उदयास्तमयकल्पनञ्च आदित्यस्य वर्तते। अत्र नैवोदेत नास्तमेत एकल एव मध्ये स्थाता। मध्ये नाम दिवसमध्ये। दिवसमध्ये एकस्वभावः एव वर्तते। नैव उदेति न अस्तम् एति। एकस्वभावः एव भवति इत्युक्तम्। अत्र दृष्टान्ततया मध्वादिवति इत्युक्तम्। तद्वत् ज्योतिरुपक्रमात्वम् अजात्वञ्च अवस्थाभेदेन प्रकृतेः उपपद्यते इत्युच्यते। कश्चित् विचारः कर्तव्यः। आदित्यस्य उदयास्तमयव्यपदेशः मधुत्वकल्पनञ्च कार्यावस्थायां भवति, कारणावस्थायाम् एकत्वेन अवस्थानं भवति इत्युक्तं किल। आदित्यविषये कथं तयोः विरोधः।
ज्योतिरुपक्रमात्वं तावत् कार्यावस्थायाम् अजात्वं प्रकृतेः कारणावस्थायाम् इत्युक्तम्। तत्र अजात्वं ज्योतिरुपक्रमात्वं च परस्परं विरुद्धधर्मौ अवस्थाभेदेन तयोः उपपत्तिः कृता। अत्र कः विरोधः अस्ति? आदित्यः कारणावस्थायाम् एकः एव भवतु। इदानीं किं बहवः आदित्याः उक्ताः वा भवता? तत्र उदयास्तमयव्यपदेशः उक्तः किल? तत्र उदयास्तमयव्यपदेशः उक्तश्चेत् आदित्यस्य स्वभावपरिवर्तनं तु उक्तमस्ति। स्वभावपरिवर्तनं तु उक्तमस्ति। तदेव अत्र इदमेव मध्वधिकरणे उक्तमस्ति। कल्पते नाम सृजति इति उच्यते चेत् मधुत्वादिकं भगवान् सृजति चेत् पूर्वं तर्हि मधुत्वदृष्टिः कर्तव्या इति उच्यते। अत्र तु मधुत्वदृष्टिः मधुत्वकल्पनं मधुत्वदृष्टिः इत्युक्तौ मधुत्वदृष्टिः अत्र अयम् आशयः पश्यन्तु। ऋग्वेदादि प्रतिपाद्य कर्मनिष्पाद्यस्य रश्मिद्वारेण प्राप्तस्य रसस्य आश्रयतया लब्धमधुव्यपदेशस्य आदित्यस्य अंशानां वस्वादिभिः भुज्यमानानाम् उपास्यत्वम्। अयम् अंशः एव अत्र अस्माकम् इष्टः। एकस्यैव आदित्यस्य वस्वादिभोग्यत्वाय मधुत्वकल्पना कृता। मधुत्वकल्पना कृता इत्यत्र को विरोधः इति मम प्रश्नः आसीत्। तस्य समाधानम् इदानीं लब्धम्। पूर्वग्रन्थः द्रष्टव्यः मध्वधिकरणे। तत्र आदित्यस्य अंशानां वस्वादिभिः भुज्यमानानाम् उपास्यत्वम् इति। तत्र किं भवति? बहुत्वम् उक्तमस्ति। ज्ञायते वा? तत्र भोक्तृभिः सह तद्भोग्यभूताः आदित्यांशाः उपास्याः इत्यर्थः इति तत्र आदित्यस्तु कदापि तत्र उपासकः इति नोक्तम्। आदित्यस्तु उपास्यः। वस्वादिभिः सह आदित्यांशाः उपास्याः इति उक्तम्। इदानीं पश्यतु। इदानीं विरोधः ज्ञातो वा? ज्योतिरुपक्रमात्वं नाम ब्रह्मकारणकत्वं। ब्रह्मकारणकत्वम् अजात्वं च परस्परविरुद्धं। तद्वत् अत्र मधुत्वस्य आदित्य एकत्वस्य च को विरोधः? उदयास्तमयव्यपदेशस्य आदित्य एकत्वस्य च को विरोधः? आदित्यः एकः भवतु। आदित्यः परमात्मा नास्ति किल? आदित्यस्य उदयः भवतु नाशः भवतु। तेन किम्? एकस्वभावत्वम् उक्तं किल? एकलः इति। एकलः इति तु अन्यत्र। वस्तुतः दिवसमध्ये एकमेव स्थाता इति एकस्वभावः। एकस्वभावः नैवोदेता नास्तवेता एकस्वभावः इति। परन्तु एकस्वभावत्वं मधुत्वं च परस्परविरुद्धं कथं भवति चेत् उदयास्तमयव्यपदेशः विरुद्धः भवति। एकस्वभावस्य उदयः अस्तमयश्च उच्यते चेत् विरोधः कथमिति द्वितीयदिने आदित्यः न भविष्यति। यदि आदित्यः उदेति नश्यति तर्हि द्वितीयदिने आदित्यः न स्यात्। अतः कारणावस्थायाम् एकः आदित्यः बहून् उदयान् बहून् अस्तमयाश्च प्राप्नोति। किं
कार्यावस्थायां प्राप्नोति इति अयं तत्र विरोधपरिहारः। मधुत्वविषये कथं विरोधः कथं परिहारः इति चेत् एकस्वभावस्य आदित्यस्य वस्त्वादिभिः भोग्यत्वाय मधुत्वोपदेशः उक्तः। तत्र वस्त्वादिभिः भोग्यत्वाय नाम एक आदित्य वस्त्वादिभिः भोग्य इति नोक्तम्। तत्र वस्त्वादिदेवता भोग्यत्वाय एकः आदित्यः नोक्तः, आदित्यांशाः बहवः। देवताः तत्र अंशान् भुञ्जते कहते वा, तदानीं बहुत्वमपेक्षितम्। एकस्वभावस्य आदित्यस्य मधुत्वव्यपदेशः कथं विरुद्धः वर्तते? बहूनां भोग्यत्वाय बहुत्वमपेक्षितम्। तस्य भवतु बहूनां भोग्यत्वम् उक्तं किल आदित्यस्य बहुभोग्यत्वं कथं भवति? पङ्क्तिः नास्ति, वस्त्वादिदेवता भोग्यत्वाय मधुत्वकल्पनम्। मधुत्वकल्पना मधुत्वदृष्टिः इति न चिन्तनीयम्। मधुत्वकथनं भोग्यत्वमस्ति, अतः तु आरोपः इति न वक्तव्यम्। प्रकृते ब्रह्मात्मकैव अजा अभिधीयते इति उक्तं। कापिलकल्पसिद्धा अजा अभिधीयते इति। अतः मया पूर्वोक्तभाष्यं द्रष्टव्यमिति प्रातः उक्तं। पूर्वोक्तभाष्ये आदित्यांशाः एव भोग्याः उक्ताः, तदानीं बहुत्वम् आगच्छति। अन्ये तु अस्मिन् मन्त्रे तेजोवर्णलक्षणा अजा एका विधीयते इति ब्रुवते ते द्रष्टव्याः। अन्ये तु अस्मिन् मन्त्रे तेजोवर्णलक्षणा अजा एका अभिधीयते इति ब्रुवते। अस्मिन् मन्त्रे तेजोवर्णलक्षणा अजा एका अभिधीयते इति ब्रुवते। ते पृष्टव्याः, किं तेजोवर्णान्येव तेजोवर्णात्मिका अजा एका उत तेजोवर्णरूपं ब्रह्मैव, किं वा तेजोवर्णकारणभूता काचिदिति। अत्र तैः एवम् उक्तमस्ति, अजा शब्देन तेजोवर्णलक्षणा एका अजा विधीयते। लोहितशुक्लकृष्णाय लोहितं छान्दोग्ये वर्तते किल, यदग्ने लोहितं रूपं तेजसस्तद्रूपं यच्छुक्लं तदपां यत्कृष्णं तदन्नस्य इति। लोहित शुक्ल कृष्ण इति वर्णः अत्र पठितः। अतः तेजोवर्णलक्षणा अजा एका विधीयते। तत्र तेषां सविधे वयं पृच्छामः, किं तेजोवर्णान्येव अजा उत तेजोवर्णात्मिका एका अजा उत तेजोवर्णरूपं ब्रह्मैव एते वा? तेजोवर्णान्येव अजा, तेजोवर्ण आत्मिका अजा उत तेजोवर्णरूपं ब्रह्मैव इति। चतुर्थः कल्पः तेजोवर्णकारणभूता काचित् अजा वर्तते वा? तेजोवर्णान्येव पुनः वदामि, पक्षत्रयं तेजोवर्णान्येव तेजोवर्णात्मिका एका अजा। मया अन्यथा उक्तं वा? मया अन्यथा उक्तं तेजोवर्णान्येव तेजोवर्णात्मिका एका अजा उत तेजोवर्णरूपं ब्रह्मैव उत तेजोवर्णकारणभूता काचित् अजा इति। प्रथमकल्पे साक्षादेव विरोधः दृश्यते। तेजोवर्णानां बहुत्वात् तेजोवर्णानां
एक अजात्वं न सम्भवति। तत्र तेजोबन्धानां बहुत्वेपि त्रिवृत्करणेन एकत्वं सम्भवति चेत् तत्र उच्यते त्रिवृत्करणे कृते बहुत्वं न गच्छति। त्रिवृत्करणम् इत्यस्य कोऽर्थः अत्र अस्य अर्धभागः अन्यस्य चतुर्थांशः अपरस्य चतुर्थांशः मिलित्वा एकं भूतं भवति किल उच्यते। तर्हि तथापि बहुत्वं तु नापैति। इमाः तिस्रो देवताः, इमाः तिस्रः देवताः, तिस्रः देवताः इत्यनेन भूतानि उच्यन्ते। तासां त्रिवृतम् एकैकाङ्करवाणी इति प्रत्येकं त्रिवृत्करणोपदेशात् प्रत्येकं त्रिवृत्करणोपदिश्यते। तासां त्रिवृतम् एकैकाङ्करवाणी इति प्रत्येकं त्रिवृत्करणोपदिश्यते। द्वितीयकल्पो विकल्प्यः। द्वितीयकल्पस्य विकल्पः क्रियते। किं तेजोवर्णरूपेण विकृतं ब्रह्मैव एका ब्रह्मैव अजा एका किं वा स्वरूपेण अवस्थितम् अविकृतम् इति द्वितीयपक्षः उच्यते। तेजोवर्णरूपेण विकृतं ब्रह्मैव अजा एका। तेजोवर्णरूपेण विकृतं ब्रह्म द्वितीयपक्षः कः? तेजोवर्णरूपं ब्रह्म इति किल। तेजोवर्णरूपेण ब्रह्मैव अजा भवति वा किं वा स्वरूपेण अवस्थितम् अविकृतम् इति। तेजोवर्णरूपेण ब्रह्मणा विकारस्य क्रियते वा? विकारं विनैव ब्रह्म तेजोवर्णरूपं वा? स्वरूपेण अवस्थितं ब्रह्म अविकृतं ब्रह्म अजा वा? तेजोवर्णरूपेण विकृतं ब्रह्म अजा वा? स्वरूपमेव तेजोवर्णरूप एवं ब्रह्म तेजोवर्णरूपेण विकृतं तदानीं ब्रह्म अजा इति न ब्रह्म तावत् अविकृतं वर्तते किल तदेव अजा इत्युच्यते चेत् न प्रथमकल्पः बहुत्वम् अनपायात् तदानीं बहुत्वमेव भवति एकत्वं वक्तुं न शक्यते। तत्र द्वितीयपक्षे अविकृतम् इति उच्यते किल अविकृतं ब्रह्मैव अजा इत्युक्तौ लोहितशुक्लकृष्णामिति विरोधः। स्वरूपेण अवस्थितं ब्रह्म तेजोबन्धलक्षणमिति कथं वक्तुं शक्यते? ब्रह्म अविकृतं चेत् तस्य तेजोबन्धरूपत्वं कथं भवति? ब्रह्मस्वरूपतः तेजस्वरूपं वा अप्स्वरूपं वा अन्नस्वरूपं वा न भवति। विकारे सत्ये भवति। विकारे सत्ये बहुत्वं भवति। विकाराभावे तेजोबन्धत्वं न भवति। तृतीयकल्पः तेजोबन्धकारणीभूता काचिदस्ति चेत् अजाशब्देन तेजोबन्धानि निर्दिश्य तैः तत्कारणावस्था उपस्थनीये इति आख्येयम्। तत्र अजाशब्देन तेजोबन्धानि निर्दिश्य तत्कारणभूता काचित् अजा इति वक्तव्यम्। तृतीये कल्पेऽपि अजाशब्देन तेजोबन्धानि निर्दिश्य तैः तेजोबन्धैः कारणावस्था उपस्थापनीया इति वक्तव्यम्। तदपेक्षया इति तृतीयपक्षः एतेषां निष्ठा भाष्यकाराणां निष्ठा। तृतीयपक्षः भाष्यकाराणां इष्टः पक्षः। परन्तु पूर्वपक्षिणा यथा उच्यते सा रीतिः नेष्टा। भवता किम् उच्यते? तेजोबन्धानां कारणीभूता काचित् इति उच्यते। मयापि तथैव उच्यते प्रकृतिः इति उच्यते। लोहितशुक्लकृष्णा इति पदेन तेजोबन्धानि निर्दिश्य तत्कारणीभूता काचित् अवस्था त्वया वक्तव्या। तदपेक्षया तेजोबन्धशब्दस्यैव लोहितशुक्लकृष्णशब्दस्य
तेजोवर्णानि इति अर्थवर्णनं कृत्वा तेजोवर्णकारणावस्था तावत् लोहितशुक्लकृष्णा इत्यनेन उच्यते वक्तव्यम्। लोहितशुक्लकृष्णपदानां साक्षात् किं बोध्यते? तेजोवर्णानि बोध्यन्ते। तत् कारणभूतं वस्तु अनन्तरं चिन्तनीयं भवता, तदेव अत्र उच्यते इति वक्तव्यं। साक्षात् तेजोवर्णानि उच्यन्ते इति चेत् एकत्वम् अजातुं बाध्यते। तेजोवर्णस्वरूपं ब्रह्म इत्युक्तौ तत्रापि विकृतं वा अविकृतं वा इति प्रश्नः भवति। तदपेक्षया तेजोवर्णकारणीभूतं किञ्चित् वस्तु इत्युक्तौ तर्हि लोहितशुक्लकृष्णशब्दस्य तेजोवर्णानि इत्यर्थः, लोहितशुक्लकृष्णशब्दस्य तेजोवर्णानि इत्यर्थः तत्कारणम् इत्यर्थवर्णने तत्र महती अनुपत्तिः। लोहितशुक्लकृष्ण लोहितशुक्लकृष्ण इत्यस्य तेजोवर्ण इत्यर्थवर्णनं तत्र अनुपत्तिर्वर्तते। अतः तत्कारणावस्था इत्युच्यते तत्र एकत्वम् अजातुं च सम्भवति इति वक्तव्यं। तदपेक्षया लोहितशुक्लकृष्णशब्दस्यैव प्रकृतिः इत्यर्थवर्णनं क्रियताम्। लोहितशुक्लकृष्णशब्दस्य भूतानि इत्यर्थवर्णनं कृत्वा तत्र बहुत्वमेव अस्ति, एकत्वं नास्ति इति अनुपत्तिप्रतिसन्धानेन तत्कारणावस्था इति अर्थवर्णकल्पनापेक्षया लोहितशुक्लकृष्णशब्दस्य साक्षादेव प्रकृति अर्थः इति उच्यताम्। ततः वरम् अजाशब्देन तेजोवर्णकारणावस्थाया श्रुतिप्रसिद्धाया एव अभिधानम्। ज्ञायते वा? ज्ञातं वा? लोहितशुक्लकृष्णशब्दस्य तत्तद्वर्णेन तेजोवर्णानि भूतानि अर्थः इत्युक्त्वा तत्र बहुत्वमेव अस्ति, एकत्वं नास्ति इत्यादि अनुसन्धानं कृत्वा तत्कारणीभूता अवस्था अर्थवर्णनम् इति कल्पनापेक्षया साक्षादेव तेजोवर्ण साक्षादेव लोहितशुक्लकृष्णा इत्यस्य प्रकृतिः अर्थवर्णनं क्रियताम्। तत्र शङ्कराचार्यैः प्रकृतेः अजाशब्देन छागत्वपरिकल्पना उपदिश्यते इत्युक्तम्। अजा इत्यस्ति, न जायते अजा इति अस्माभिः अर्थवर्णनं कृतं। तैस्तु किमुक्तं? छागत्वपरिकल्पनं कृते क्रियते। अजात्वेन रूपेण अजात्वं छागत्वं, छागत्वेन रूप्यते प्रकृतिः। यथा चन्द्रत्वेन मुखं रूप्यते, सुधात्वेन रूपेण अर्थः रूप्यते, वचसः अर्थः रूप्यते। अजाशब्देन छागत्वपरिकल्पनं क्रियते इति शङ्कराचार्यैः उक्तं। तत् असङ्गतनिष्प्रयोजनत्वात्। आत्मानं रथिनं विद्धि इत्यादिषु ब्रह्मप्राप्ति उपायताख्यापनाय तत्र रूपणं कृतम्। आत्मानं रथिनं विद्धि शरीरं रथमेव तु, बुद्धिं तु सारथिं विद्धि मनः प्रग्रहमेव च इत्युक्तम्। तत्र ब्रह्मप्राप्तौ उपायत्वं प्रतिपादयितुम् आत्मादीनां तत्र रथ्यादिरूपेण रूपणं कृतम्। एवमेव आदित्ये मधुत्वरूपणं कृतम्। वस्वादीनां भोग्यत्वख्यापनाय, मधु इत्युक्तौ भोग्यत्वं भवति, वस्वादीनां भोग्यत्वख्यापनाय तत्र मधुत्वकल्पनं कृतम्। तद्वत् अस्यां प्रकृतौ छागत्वकल्पनं क्रियते चेत् को उपयोगः? वस्वादीनां भोग्यत्वार्थम् आदित्ये मधुत्वव्यपदेशः कृतः, मधुत्वपरिकल्पनं कृतम्। अत्र छागत्वपरिकल्पनेन
को उपयोगः प्रत्युत विरोधः वर्तते कृत्स्न जगत्कारणभूतायाः प्रकृतेः स्वस्मिन् अनादिकालसम्बद्धानां सर्वेषां चेतनानां निखिल सुख दुःखोपभोग अपवर्ग साधनभूतायाः अचेतनायाः इत्यनेन किमुक्तम् चेतनानां स्वस्मिन् सम्बन्धं प्रति प्रकृतिः कारणम् इति लब्धम् स्वस्मिन् अनादिकालसम्बद्धाः चेतनाः तेषां चेतनानाम् अचेतनभूता इयं प्रकृतिः सुख दुःख उपभोग अपवर्ग साधनभूता इयम् अजा कथं वर्तते अत्यल्प प्रजा सर्गकर आगंतुक संगम चेतन विशेषैक रूप अत्यल्प प्रयोजन साधन इति छेदः दर्पणे वर्तते अत्यल्प प्रजा सर्गकरी मया तु प्रथमतः सार्थः उक्तः अनन्तरम् अत्यल्प प्रजा सर्गकरः यः आगन्तुक संगमः तद्विशिष्टः यः चेतन विशेषः इति व्याख्यानं कृतमस्ति तत्रापि दोषः नास्ति एवमेव स्वीकुर्मः अत्यल्प प्रजा सर्गकरी अजा आगन्तुक संगम आगन्तुकः यः संगमः तद्विशिष्ट चेतन विशेष अनुरूप इत्यर्थः अत्यल्प प्रयोजन साधन नाम दुग्धादिकं ददाति अनन्तरं स्वपरित्याग अहेतुभूत स्वपरित्यागं प्रति छागः अज स्वपरित्यागं प्रति स्वयं कारणं न भवति स्वस्य परित्यागं स्वयं कथं कारणं भवति स्वपरित्यागं प्रति अहेतुभूत स्वसंबंधी परित्याग अजय प्रयोजनमस्ति इति कृत्वा तां त्यजन्ति इति कृत्वा अजय किञ्चित् प्रयोजनमस्ति जनानाम् इति कृत्वा ते तथा नास्ति जनानां स्वपरित्यागं प्रति अहेतुभूता अज स्वकर्तृक स्वकर्मक परित्यागः स्वं स्वस्यैव परित्यागं न करोति अजा तावत् स्वस्यैव परित्यागं स्वयमेव न करोति स्वपरित्यागं प्रति अजान हेतुः अजायाः परित्यागं प्रति अजा कथं हेतुः भवति परित्याग शब्दस्य कः अर्थः तत्कर्मक त्यागः स्वकर्मक त्यागः स्वयमेव कथं कर्तुं शक्यते स्वकर्मक त्यागः स्वयमेव कर्तुं न शक्यते प्रकृतिस्तावत् स्वत्यागं स्वयमेव करोति स्वसंबंधी परित्याग समर्थः अजा तावत् स्वसंबंधी अजान्तरमस्ति किल तत्परित्यागं कर्तुं शक्नोति अजा स्वभावविषयः अजा स्वस्य परित्यागं कर्तुं न शक्नोति परन्तु अजान्तरमस्ति किल अजान्तरं त्यक्तुं तु शक्नोति नेच्छति चेत् अजान्तरं त्यक्त्वा गच्छति परन्तु स्वेनैव स्वस्य परित्यागः केनापि कर्तुं न शक्यते इति अजापक्षे सम्यक् जातम् प्रकृतिः कथमस्ति स्वपरित्यागं प्रति हेतुभूता प्रकृत्या किल प्रकृतेः परित्यागः क्रियते मोक्षविषयेपि तत्र साङ्ख्ये तथैव उच्यते प्रकृतिरेव मोक्षकारणमिति उच्यते
स्वपरित्यागं प्रति हेतुभूता प्रकृतिः, स्वसंबंधी परित्याग असमर्थ प्रकृतिः। स्वसंबंधी चेतनस्य परित्यागं प्रति प्रकृतिः न कारणं। प्रकृतिः स्वयमेव निवर्तते रङ्गस्य दर्शयित्वा निवर्तते, यथा नर्तकीं दृष्ट्वा स्वयमेव निवर्तते इति। अतः स्वपरित्याग हेतुभूतत्वं प्रकृतौ, स्वपरित्याग अहेतुभूतत्वं छागे। प्रकृतिः स्वस्याः परित्यागार्थं समर्था भवति, अजातु तथा न भवति। प्रकृतिस्तावत् स्वसंबंधी परित्यागं प्रति समर्था न भवति, परन्तु अजा स्वसंबंधी परित्यागं प्रति समर्था भवति। चेतनान्तरं तु अजातु त्यजति। अतः परस्पर विरोधे सति तद्रूपत्व परिकल्पनं विरुद्धम्। अजामेकाम् अयोक्येकः अयोन्यः इति इत्यत्र अजाशब्दस्य विरूपार्थ परिकल्पनं च न शोभनम्। अजामेकाम् इत्यत्र अजाशब्दस्य छागः अर्थः। सत्यम्। अत्र अजामेकाम् इत्यत्र अजाशब्देन छागत्व परिकल्पनं क्रियते इत्युक्तम्, परन्तु अयोक्येकः इत्यत्र जीवः उच्यते इत्युच्यते चेत् तर्हि वैरूप्यं भवति। वैरूप्यं तावत् विरुद्धमस्ति। एकस्यैव शब्दस्य एकस्मिन्नेव प्रकरणे भिन्नभिन्नार्थकत्वं तु न स्वीक्रियते। एकत्र यौगिकत्वम् अन्यत्र एवम् एकत्र तावत् यौगिकत्वम्, एकत्र तु छागत्वपरिकल्पनम्। अस्माकं पक्षे त्रिष्वपि शब्देषु अजा अजः अजः इति स्थलत्रयेपि न जायते इति अजा अजः इत्येव उच्यते। अतः त्रिष्वपि स्थलेषु यौगिकत्वं स्वीकृतम्। लिङ्गभेदः वर्तते यत्र लिङ्गभेदः अस्ति चेदपि प्रकृतिः एका किल, तर्हि अर्थभेदः किमर्थं क्रियते? नरः नारी इत्यस्ति, नरशब्दस्य मनुष्यः इत्यर्थः, नारीशब्दस्य अन्य अर्थः उच्यते वा? तथा च नास्ति। सर्वत्र छागत्वं परिकल्प्यते इति चेत् अस्तु, सर्वत्र छागत्वं परिकल्प्यते इति चेत् जहात्येनां भुक्तभोगाम् अयोन्या इति विदुषः आत्यन्तिकप्रकृतित्य परित्यागं कुर्वतः अनेन वा अन्येन वा पुनरपि सम्बन्धयोग्य छागत्वपरिकल्पनमिति परिकल्पनम् अत्यन्तविरुद्धम्। तत्र उच्यते जहात्येनां भुक्तभोगाम् अजः अन्यः इत्यस्ति। तत्र अत्यन्तप्रकृतिपरित्यागं यः करोति, तस्य किं भवति? जहात्येनां भुक्तभोगाम् अयोन्यः इति वर्णनं दृश्यते मुक्तस्य विषये, परन्तु अयोन्यः इत्यत्र अजशब्देन छागः यदि विवक्ष्यते, छागः जहात्येनां भुक्तभोगाम् अयोन्यः इति वक्तुं न शक्यते। छागस्तु भुक्तभोगाम् अन्याम् अजां जहाति सम्यगेव, परन्तु मुक्तस्य तस्य कथं सादृश्यं? मुक्तस्तु पुनः कदापि तत्र प्रकृतिसम्बद्धवान् न भविष्यति। अयं छागः पुनः तथा भवति इति वक्तुं न शक्यते। आत्यन्तिकप्रकृतिपरित्यागं कुर्वतः अनेन अन्येन वा पुनरपि सम्बन्धयोग्य छागत्वपरिकल्पनम् अत्यन्तविरुद्धम्। न संख्योपसंग्रहादपि नानाभावादितिरेकाच्च इति सूत्रम्। अत्र
पुनः सांख्यप्रक्रियायाः तत्र आश्रयणं क्रियते इति शङ्कायाः समाधानं क्रियते। एवं संगतिः उक्ता शुकप्रकाशिकायाम् अजाशब्दस्य स्वतन्त्रप्रकृत्युपस्थापकत्वे विशेषाभावात् वाक्यान्तरानुरोधेन प्रकृतेर्ब्रह्मात्मकत्वं साधितम्। अजाशब्दः वर्तते, तत्र स्वतन्त्रा प्रकृतिः उच्यते इत्यत्र किं प्रमाणम्? तादृशं पदम् अत्र पार्श्वे अस्ति वा? नास्ति। अतः तत्र वाक्यान्तरानुरोधेन अणोरणीयान् इत्यादिकम् उक्तं किल, प्रकरणानुरोधेन अत्र उच्यमाना प्रकृतिः अजा ब्रह्मात्मिकैव इति अत्र निरूपितम्। परन्तु तद् अत्र अनुपन्नं बृहदारण्यके। यतः परमात्मपरत्वं यदि स्वीक्रियते संख्याधिक्यं भवति। परमात्मपरत्वे संख्याधिक्यं भवति। परमात्मना विनापि संख्यापूरणेन अब्रह्मात्मिका प्रकृतिरिति विशेषनिश्चयः अत्र भवति। तत्र अब्रह्मात्मिका अजा उच्यते इति अब्रह्मात्मकत्वरूपविशेषनिष्ठायकं किमपि नास्ति। अब्रह्मात्मकत्वरूपविशेषनिष्ठायकं किमपि नास्ति तत्र उक्तम्। इदानीं किम् उच्यते? विशेषनिश्चयकम् अस्ति। किं निश्चायकम्? यदि ब्रह्म अतिरिक्तं स्वीक्रियते तर्हि संख्याधिक्यं भविष्यति। एतादृश संख्याधिक्यापत्तिरिति यः अंशः स एव अब्रह्मात्मकत्वरूपविशेषस्य निश्चायकः इति संगतिः। नानाभावादतिरेकाच्च। बृहदारण्यके एवं वाक्यमस्ति, यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः तमेवं मन्य आत्मानं विद्वान् ब्रह्मामृतोऽमृतम् इति। तमेवं मन्य किल? तमेव मन्य वा? तमेव मन्य आत्मानं। तमेव अन्य आत्मानं। तमेवं मन्य वा तमेव मन्य वा? तमेव मन्य इति अस्ति वा? अत्र अयं मन्त्रः कापिलतन्त्रसिद्धतत्त्वप्रतिपादनपरः इति पूर्वपक्षः, उत न इति सन्देहः। तमेव मन्य आत्मानम् इत्येव पाठः उचितः। अत्रापि अस्ति। अत्र मया तमेव मन्य इत्येव पठितमस्ति, पुस्तके परिष्कृतमस्ति। तमेवं मन्य इति। तमेव मन्य आत्मानं विद्वान् ब्रह्मामृतोऽमृतम् इत्यस्ति। अयं मन्त्रः कापिलतन्त्रसिद्धतत्त्वप्रतिपादनपरः इति पूर्वपक्षः, न इति सिद्धान्तः। पूर्वपक्षी वदति यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः तमेव मन्य आत्मानं विद्वान् ब्रह्मामृतोऽमृतम् इत्यस्ति किल। तत्र तन्त्रसिद्धतत्त्वप्रतिपादनमेव क्रियते इति। कथं? पञ्चशब्दविशेषितात् पञ्चजनशब्दात् पञ्चविंशतितत्त्वानि प्रतीयन्ते। कथं? पञ्चजनाः इत्यस्ति। पञ्चजनाः इति भवति। गन्धर्वाः, पितरः, देवाः, असुराः, रक्षाग्नं शिव पञ्चजनाः इति। तत्र पञ्चजनशब्दः अन्यत्रापि प्रसिद्धः वर्तते। स्युष्पुमांसो पञ्चजनाः इत्यस्ति। स्युप्पुमांसः पञ्चजनाः, यातुधानाः पञ्चजनाः इत्यस्ति। पञ्चजनाः इति राक्षसानां नाम। एवं
गन्धर्वाः पितरः देवाः असुरा रक्षागुंसि च वा पञ्चजनाः इति पञ्चजनाः इति शब्दः अन्यत्रापि प्रयुक्तः वर्तते। तर्हि भवद्भिः उच्यते पञ्चजनाः इत्यनेन 25 तत्त्वानि उच्यन्ते इति कथम् इति चेत् एतदुक्तं भवति इति वदति। पञ्चजनाः इति समासः समाहारविषयः इति। तत्र गन्धर्वाः पितरः देवाः असुराः रक्षागुंसि इति चेत् तत्र पञ्च इति व्यर्थम्। पञ्चजनाः इति वस्तु पञ्चजनाः ते पञ्चजनाः इति कुतः उच्यते? तत्र वदति पञ्चजनाः इति समासः समाहारविषयः इत्युक्तम्। पञ्चानां जनानां समूहः इति अस्ति वा? समूहाः पञ्चजनाः इति अस्ति। द्वितीयपञ्चशब्दस्य सार्थक्याय पञ्चजनशब्दः प्रकृते प्रसिद्धपञ्चजनपरः नास्ति। पञ्चजनशब्दः प्रकृते प्रसिद्धपञ्चजनपरः नास्ति। कुतः? प्रसिद्धपञ्चजनपरत्वे द्वितीयपञ्चशब्दः व्यर्थः भवति इति। पञ्चानां जनानां समाहारः पञ्चजनम् इति स्यात्। पञ्चजनाः पञ्चपुल्यः इति भवति। तत्र पञ्चजनमिति स्थाने पञ्चजनाः इति लिङ्गव्यत्ययः वर्तते छान्दसः। त्रयाणां भुवनानां समाहारः त्रिभुवनम्। तत्र त्रिभुवनम् इति भवति। अथवा पञ्चानां जनानां समाहारः पञ्चजनी इत्यपि भवितुमर्हति। अत्र अयमाशयः त्रयाणां लोकानां समाहारः त्रिलोकी। त्रिलोकी इत्यत्र स्त्रीलिङ्गं वर्तते। तर्हि स्त्रीलिङ्गेन प्रकृते भवेत् इति चेत् तत्र अपवादः वर्तते। त्रयाणां भुवनानां समाहारः त्रिभुवनी इति नास्ति, त्रिभुवनम् इत्येव अस्ति। स्त्रीलिङ्गस्य अपवादः त्रिभुवनशब्दे वर्तते। तद्वत् अत्रापि स्त्रीलिङ्गाभावः भवितुमर्हति। पञ्चजनाः इति लिङ्गव्यत्ययः छान्दसः। ते च समूहाः कति इत्यपेक्षायां पञ्चजनशब्दविशेषणेन प्रथमेन पञ्चशब्देन समूहाः पञ्च इति प्रतीयन्ते। यथा पञ्चपुल्यः इति। पञ्चपुली इत्युच्यते। पञ्चपुल्यः कति? पञ्चपुल्यः इति। स्त्रीलिङ्गप्राप्ति उत्सर्गतः त्रिभुवनशब्दस्थले अपवादः यथा श्रूयते तथा अत्र न श्रूयते, अतः छान्दसः वर्तते। सत्यं तदेव श्रुतप्रकाशिकायां रसे वर्तते। त्रिभुवनशब्दः मया एवम् उक्तमस्ति। त्रिभुवनशब्दः अन्यलिङ्गेपि यथा वर्तते तद्वत् अत्रापि स्त्रीलिङ्गभिन्नलिङ्गे भवितुमर्हति इति मया उक्तं। परन्तु भाष्यकारैः लिङ्गव्यत्ययः छान्दसः इत्युक्तम्। तेन एवं लभ्यते त्रिभुवनशब्दे अपवादः दृश्यते, तद्वत् अत्र अपवादः न दृश्यते इति कृत्वा छान्दसः इति वक्तव्यम्। सत्यम्। ते च समूहाः कति इत्यपेक्षायां पञ्चजनशब्दविशेषणेन प्रथमेन पञ्चजनशब्दस्य विशेषणं यत् प्रथमं पञ्चपदम्, तेन एते समूहाः पञ्च इति प्रदीयन्ते। पञ्चपुल्यः इति वदति।
अतः पञ्चपञ्चजनाः इति 25 पदार्थाः अवगताः। 25 पदार्थाः अवगताः। ते कथमे इत्यपेक्षायां 25 तत्त्वानि लब्धानि। मोक्षाधिकारः वर्तते इति कृत्वा मुमुक्षुभिः ज्ञातव्याः स्मृतिप्रसिद्धाः कापिलस्मृतिप्रसिद्धाः 25 पदार्थाः एव गृह्यन्ते। मूलप्रकृतिः अविकृतिः महदाद्याः प्रकृतिविकृतयः सप्त। अनन्तरं षोडशकश्च विकारः न प्रकृतिः न विकृतिः पुरुषः इति हि कापिलानां प्रसिद्धिः। ज्ञातं वा? अत्र यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः तमेवन्य आत्मानं विद्वान् ब्रह्मामृतो मृतम् इति अस्ति। श्लोकार्थः पूर्वपक्षरीत्या यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः इत्यस्ति किल। यस्मिन् आत्मनि पूर्वपक्षरीत्या अर्थवर्णनम्। यस्मिन् आत्मनि पञ्चजनाः 25 तत्त्वानि आकाशश्च प्रतिष्ठितः। आकाशो नाम प्रकाशत्वम्। आकाशश्च प्रतिष्ठितः लिङ्गविषये चिन्ता न कर्तव्या। श्रुतिवाक्यम्। यस्मिन् 25 तत्त्वानि प्रकाशमानत्वञ्च प्रतिष्ठितम् इति। भोः तेषां मते आहत्य 25 तत्त्वानि आत्मनि 25 तत्त्वानि प्रतिष्ठितानि इति कथं वक्तुं शक्यते? आत्मनि प्रकाशमानता अस्ति इति स्वीकर्तुं शक्यते। आत्मनि 24 तत्त्वानि प्रकाशमानत्वञ्च प्रतिष्ठितम् इति वक्तुं शक्यते। 25 तत्त्वानि प्रतिष्ठितानि इति कथं वक्तुं शक्यते? प्रश्नः ज्ञायते वा? इति चेत् 25 तत्त्वेषु 24 तत्त्वानि आत्मनि प्रतिष्ठितानि। आत्मा तावत् स्वस्मिन् विषयतया प्रतिष्ठितम्। विषयतया प्रतिष्ठितम् इति दर्पणे लिखितमस्ति। आत्मा तावत् चैतन्यस्वरूपः। सः तावत् स्वस्य स्वेतरस्य च प्रकाशकः। स्वस्य स्वेतरस्य च प्रकाशकः। तर्हि यस्मिन् आत्मनि विषयतया आत्मा स्वरूपतः 24 तत्त्वानि च भवन्ति। तथा अन्वयः भवति वा इति चेत् विषयत्व आधार्यत्व अनितरसम्बन्धेन आत्मनि 25 तत्त्वानि सन्ति। प्रकाशमानता च वर्तते। तमेवम् अन्य आत्मानम् अन्यः प्रकृत्यादिविविक्तः इत्यर्थः। अन्यशब्दस्य प्रकृत्यादिविविक्तः अर्थः। तम् आत्मानं विद्वान् तमेव एवं तम् आत्मा तमेवमन्यम् आत्मानं तमेवमन्य आत्मानं किमस्ति? तमेवमन्य आत्मानं किल। अन्यः प्रकृत्यादिविविक्तः इत्यर्थः। तम् एवं तम् आत्मानं विद्वान् अन्यः प्रकृत्यादिविमुक्तः प्रकृत्यादिविविक्तः ब्रह्म अमृतं भवति। एवमन्य आत्मानं विद्वान् ब्रह्मामृतोऽमृतम्
तम एवं विद्वान अन्यः प्रकृति विविक्तः सन् ब्रह्म अमृतं भवति, अमृतो भवति, अन्यः अमृतः ब्रह्म भवति इति अन्वयः पूर्वपक्षमते। अतः तन्त्रसिद्धतत्त्वप्रतिपादनपरः अयं श्लोकः इति पूर्वपक्षः। सिद्धान्ती वदति इति प्राप्ते प्रचक्षमहे न संख्योपसंग्रहादपि इति। पञ्चपञ्चजनाः इत्तु पञ्चविंशतिसंख्या उपसंग्रहात् अपि अस्मिन् अधिकरणे पूर्वपक्षरीत्या श्लोकार्थः अत्यन्तं मुख्यः। तथा श्लोकार्थः वर्ण्यते चेदेव सिद्धान्तरीत्या श्लोकार्थः का इति भेदः प्रदर्शयितुं शक्यते। संख्योपसंग्रहादपि इत्यस्ति किल, पञ्चपञ्चजनाः इत्यत्र पञ्चविंशति संख्या उपसंग्रहादपि न तन्त्रसिद्ध तत्त्वप्रतीतिः संख्योपसंग्रहादपि इति। कुतः? नानाभावात्। नानाभावः इत्यत्र पृथक्त्वं विवक्षितम्। नानाभावः इत्यत्र पृथक्त्वम् अन्यत्वं विवक्षितम्, न तु बहुत्वम् इति प्रकाशिका। नानाशब्देन तत्र पृथक्त्वम् एव विवक्षितम् भवतु। प्रकृते पश्यामः, नानाभावात् येषां पञ्चसंख्याविशेषितानां पञ्चजनानां तन्त्रसिद्धेभ्यः तत्त्वेभ्यः पृथग्भावात् इति भाष्यम्। नानाभावात् पृथक्त्वात् इति। विना नाना हि पृथक् इति नैघण्टिकः। विना नाना हि पृथक् इति नैघण्टिकः। इदम् अस्माभिः सम्यक् ज्ञातव्यम्। नाना विना हिरुक् इति अस्ति। पृथक् एते शब्दाः समानार्थकाः इति निघण्टुः वदति। अस्माकं सिद्धान्तस्य अत्यन्त आनुकूल्यं वर्तते। एवं धर्मान् पृथक् पश्यन् इत्यत्र पृथक् शब्दस्य भिन्नः इत्यर्थवर्णनं क्रियते माध्वये। अस्माभिस्तु पृथक् शब्दस्य तावत् भिन्नार्थकत्वं नोच्यते, पृथक् सिद्धार्थकत्वम् उच्यते, विनाभूतार्थकत्वं स्वीक्रियते। निघण्टुः तत्र अस्माकम् अत्यन्तम् अनुकूलः। तन्त्रसिद्धेभ्यः तत्त्वेभ्यः पृथग्भावात् यस्मिन् पञ्चपञ्चजनाः आकाशश्च प्रतिष्ठितः इत्येतेषां यच्छब्दनिर्दिष्टब्रह्माश्रयतया ब्रह्मात्मकत्वं हि प्रतीयते। यस्मिन् पञ्चपञ्चजनाः आकाशश्च प्रतिष्ठितः, अयमाश्रयः संख्योपसंग्रहादपि। वस्तुतः संख्योपसंग्रहः तत्र नास्ति। पञ्चपञ्चजनाः इत्यनेन पञ्चविंशतिसंख्या नोच्यते सिद्धान्ते। पञ्चविंशतिसंख्या उच्यते चेदपि नानाभावात् पञ्चसंख्याविशेषितानां पञ्चजनानां तन्त्रसिद्धेभ्यः तत्त्वेभ्यः पृथक्त्वमेव अत्र श्रूयते। अत्र ये पञ्चपञ्चजनाः उक्ताः ते तन्त्रसिद्धपदार्थेभ्यः पृथग्भूताः एव। अत्र ये पञ्चपञ्चजनाः उक्ताः ते तन्त्रसिद्धपदार्थभिन्ना एव इति उच्यते। कुतः चेत् यस्मिन् पञ्चपञ्चजनाः आकाशश्च प्रतिष्ठितः इति यच्छब्दनिर्दिष्टे ब्रह्मणि पञ्चपञ्चजनाः आकाशश्च प्रतिष्ठितः इत्यनेन सर्वेषां ब्रह्मात्मकत्वम् उक्तम्। तमेवमन्य आत्मानं विद्वान् ब्रह्मामृतोऽमृतम् इत्यत्र तमिति परामर्शेन यच्छब्दनिर्दिष्टं ब्रह्मेत्यवगम्यते। यस्मिन् पञ्चपञ्चजनाः आकाशश्च प्रतिष्ठितः तमेवं तम्
इत्यनेन परमात्मा उच्यते। यच्छब्देन यो निर्दिष्टः स एव तच्छब्देन निर्दिष्टः। अतः किम् आयाति इति चेत् तन्त्रसिद्ध तत्त्वेभ्यः पृथग्भूताः एव पञ्चजनाः इति न तन्त्रसिद्धा एते। अतः तेभ्यः पृथग्भूता इति पङ्क्तिरस्ति। अतः तेभ्यः पृथग्भूताः पञ्चजनाः इति न तन्त्रसिद्धा एते। तेभ्यः तन्त्रसिद्धेभ्यः पदार्थेभ्यः पृथग्भूताः पञ्चजनाः इति न तन्त्रसिद्धा एते। तदेव निगमयति। तत्पृथग्भूताः इति कृत्वा एते तन्त्रसिद्धाः न भवन्ति इति। पञ्चपञ्चजनाः इति अपि वक्तव्यं। पृथग्भूताः पञ्चपञ्चजनाः इति न तन्त्रसिद्धाः एते इति वक्तव्यम्। किमिति? अतः तेभ्यः पृथग्भूताः पञ्चजनाः इति न तन्त्रसिद्धाः एते इति अस्ति किल। पञ्चपञ्चजनाः इति वक्तव्यमिति वा? पाठः कथमस्ति? पञ्चजनाः इति अस्ति। तेभ्यः पृथग्भूताः पञ्चजनाः इति पञ्चपञ्चजनाः इत्येव वक्तव्यम्। पञ्चजन इति कथने सति तथैव खलु क्रमः। पञ्चपञ्चजनाः इति यत् श्रुतम् इदानीं अर्थभेदः कः आगतः? तत्र तमेवन्य आत्मानं विद्वान् ब्रह्मामृतोऽमृतम् इत्यत्र तमिति परामर्शेन यच्छब्दनिर्दिष्टं ब्रह्मेति अवगम्यते। यच्छब्दनिर्दिष्टं ब्रह्मेति अवगम्यते। यच्छब्दनिर्दिष्टं ब्रह्मेति अवगम्यते। अतः तेभ्यः पृथग्भूताः पञ्चजनाः इति न तन्त्रसिद्धाः एते। किमिति भवता पृच्छते? पञ्चजनाः इत्येव वक्तव्यमिति किमर्थम्? एवं कथने सत्यपि समानेव वर्तते। पृथग्भूताः पञ्चजनाः इति का अनुपत्तिः का? तत्रापि विषयवाक्ये किम् उपातम्? यस्मिन् पञ्चजनाः आकाशस्य प्रतिष्ठितः इति। एवम् अत्र उपाते कि यस्मिन् पञ्चजनाः इति पूर्वमपि लिखितं। तत्रापि यस्मिन् पञ्चजनाः आकाशस्य प्रतिष्ठितः। तत्र कापि अनुपत्तिर्नास्ति। पञ्चजनाः इति पञ्चपञ्चजनाः इति अनुक्तापि पञ्चसङ्ख्या विशिष्टा पञ्चजनाः एवं। तत्र पञ्चजनाः इति तु तन्त्रसिद्धपञ्चजनाः न इत्युक्तौ तावता तन्त्रसिद्धाः पञ्चजनाः एते न भवन्ति इत्युक्तौ तदनन्तरं वक्तव्यं किम् अस्ति? तत्र एते पञ्चजनाः तन्त्रसिद्धाः न भवन्ति चेत् पञ्चपञ्चजनाः अपि तन्त्रसिद्धाः न भवन्ति इति भविष्यति। अतिरेकः अत्र स्वारस्यं किमिति चेत् पञ्चजनाः इत्यत्रैव विचारः महान्। पूर्वपक्षिमते पञ्चजनाः इत्यनेन पञ्चत्वविशिष्टाः केचित् उच्यन्ते, केचित् पदार्थाः उच्यन्ते, कानिचित् तत्त्वानि उच्यन्ते पूर्वपक्षिमते। सिद्धान्ते तु पञ्चजनाः इति केचित्, पञ्चजननामकाः केचित्, सप्तर्षिः इति उच्यते किल। तद्वत् सप्तर्षयो नाम केचित्, सप्तर्षयः इत्युच्यते। वसिष्ठः सप्तर्षिः, कैयते उक्तं द्वौ सप्तर्षि, त्रयः सप्तर्षयः इत्युक्तम् इत्यपि भावप्रकाशिकायां उक्तं वर्तते। सप्तर्षयः इति तु प्रयोगः समीचीनः। एकम् उदाहरणं वदामि। लाल्कुडी इति प्रसिद्धं स्थलं वर्तते। तत्रत्यानां केषाञ्चित् इदानीमपि सप्तर्षिः इति नामधेयं भवति। तेषां मध्ये सप्तर्षिः इति नाम प्रसिद्धं वर्तते। एकः सप्तर्षिः भवति वा? सप्तर्षिः इति कश्चित्
ते तु सप्तऋषयः सप्त तद्वत् पञ्चजनाः इति केचित् ते के कति पञ्च इति सिद्धान्ते अर्थः एवञ्च पञ्चजनशब्दार्थे भेदः प्रदर्श्यते चेत् सर्वं सिद्धं भविष्यति इति अभिप्रायः इदानीं ज्ञातं वा अतः तेभ्यः तन्त्रसिद्धेभ्यः पृथग्भूता एव एते पञ्चजनाः इति न तन्त्रसिद्धाः एते अतिरेकाच्च पृथग्भावः कथं ज्ञायते यस्मिन् इति उक्तत्वात् ब्रह्मात्मकत्वम् उक्तं ब्रह्मनिष्ठत्वम् उक्तं ब्रह्मनिष्ठत्वञ्च उक्तं ब्रह्मनिष्ठत्वम् उक्तं चेत् तन्त्रसिद्धतत्त्वानां ब्रह्मात्मकत्वं नास्ति अयम् एकः विषयः अतिरेकाच्च इत्यस्ति तन्त्रसिद्धेभ्यः तत्त्वेभ्यः तमिति परामर्शने यच्छति निर्दिष्टं ब्रह्म इति अवगम्यते इति का युक्तिः येन विज्ञानेन मोक्षः भवति तत् ब्रह्मैव भवितुमर्हति इति विज्ञानं भो यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः तमेव मन्यात्मानम् इत्यस्ति किल यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः तं यस्मिन् एते सर्वे सन्ति तम् इत्युक्तौ सः तदपेक्षया अतिरिक्तः किल सः परमात्मा किल पञ्चजनाः केचित् भवद्रीत्या पञ्चविंशति तत्त्वानि इत्युच्यताम् पञ्चविंशति तत्त्वानि इति उच्यते चेदपि तेषाम् आधारतया इच्छब्दार्थः उक्तः मया पूर्वपक्षरीत्या कथञ्चित् कश्चित् अन्वयः उक्तः परन्तु यथाश्रुततया कः अर्थः भविष्यति पञ्चविंशति तत्त्वानाम् आधारतया कश्चित् पदार्थः उक्तः सः ज्ञातव्यः सः ज्ञायते चेत् सः अमृतः भवति ब्रह्म भवति प्रकृतिविविक्तः भवति इत्युक्तौ तर्हि सः कथं पञ्चविंशति तत्त्वेषु अन्तर्गतः भविष्यति एवञ्च पञ्चविंशति तत्त्वानां तदाधारकत्वं लभ्यते तर्हि ब्रह्माधारकत्वं लभ्यते ब्रह्मात्मकत्वं लभ्यते इत्यर्थः इतः परम् अत्र कः क्लेशः अस्ति अत्र यच्छब्दनिर्दिष्टं ब्रह्म इति अवगम्यते इति तदनन्तरं कः क्लेशः अस्ति यच्छब्दनिर्दिष्टं ब्रह्म चेत् कथम् अवगम्यते ब्रह्म इति नावगम्यतां तदपेक्षया अतिरिक्तं किञ्चित् आधारभूतमिति अवगम्यते किल तस्य आधारस्य ब्रह्म इति नाम तस्य कः क्लेशः तादृश आधारः पदार्थः साङ्ख्यमते स्वीक्रियते वा नास्ति किल सिद्धान्ते उपपत्तिरस्ति तथा नानाभावात् इत्यत्र पृथग्भावात् इत्यर्थः अतिरेकाच्च तन्त्रसिद्धेभ्यः तत्त्वेभ्यः अत्र तत्त्वातिरेको भवति यच्छब्दनिर्दिष्टः आत्मा आकाशश्च अत्र अतिरिच्येते आकाशश्च प्रतिष्ठितः इति पूर्वपक्षरीत्या आकाशशब्दः प्रकाशः प्रकाशमानत्वम् इत्यर्थवर्णनं कृतं वस्तुतः आकाशशब्दार्थः प्रसिद्धः आकाशः तत्र यच्छब्दनिर्दिष्टः आत्मा च तन्त्रसिद्धेभ्यः अतिरिक्ततया अत्र प्रतीयते अतः तं षड्विंशकमित्याहुः सप्तविंशपथापरे इति श्रुतिप्रसिद्ध सर्वतत्त्वाश्रयभूतः सर्वेश्वरेश्वरः परमपुरुषः अत्र अभिधीयते ज्ञायते वा यदि पञ्चजनाः इत्यनेन पञ्चविंशति तत्त्वानि स्वीक्रियन्ते तर्हि किमायाति आत्मनः यच्छब्दनिर्दिष्टस्य आकाशस्य च का गतिः कुत्र प्रवेशः भविष्यति ज्ञातं वा तत्र समाधानं वदति प्रवेशः न भविष्यति अत्र वदति अतः अतिरेकः वर्तते पञ्चविंशति तत्त्वेभ्यः अतिरेकः दृश्यते इत्युच्यते अतः तं षड्विंशकमित्याहुः सप्तविंशपथापरे इति श्रुतिप्रसिद्ध सर्वतत्त्वाश्रयभूतः परमपुरुषात्र अभिधीयते मया पूर्वे उक्तं यदि कालस्य गणना क्रियते सः सप्तविंशकः भवति अन्यथा तु सः षड्विंशकः भवति कुत्रचित् सः पञ्चविंशः इत्युक्तः वर्तते
तत्स्थत्वात् पञ्चविंशोस्तु इति अत्र गणनायां पञ्चविंशः इति कथं पञ्चविंशः जीवः पञ्चविंशः तत्र जीवः परमात्मविशिष्टः वर्तते इति कृत्वा पञ्चविंशतिपदार्थाः इत्युक्ताः परमात्मा भवति न संख्योपसंग्रहादपि इति अपिशब्दस्य पञ्चपञ्चजना इत्यत्र पञ्चविंशत्वप्रतिपत्तिरेव न सम्भवति इत्यभिप्रायः अपिशब्देन अनौचित्यं सूचितं कथं तत्र वदति कथं पञ्चभिरारब्ध समूहपञ्चकाभावात् किं तेषां पक्षे पञ्च समूहाः स्वीक्रियन्ते वा बहुभिरेव किं पद्यमुपात्तं मूलप्रकृतिरकृति महदाद्या प्रकृतिविकृते सप्त षोडश विकाराः इति षोडशविकाराः इत्युक्तं तत्र पञ्च इति रीत्या तत्र विभागः भवतापि न कृतः न हि तन्त्रसिद्धतत्त्वेषु पञ्चसु अनुगतं संख्यानिवेशनिमित्तं जात्याद्यस्ति अनुगतं संख्यानिवेशनिमित्तं जात्यादिकमस्ति न च वाच्यं पञ्चकर्माणि पञ्चज्ञानेन्द्रियाणि पञ्चभूतानि पञ्चतन्मात्राणि अवशिष्टानि पञ्च इति अवान्तरसंख्या अत्र एवम् उच्यते पञ्चकर्मेन्द्रियाणि पञ्चज्ञानेन्द्रियाणि पञ्चमहाभूतानि पञ्चतन्मात्राणि अवशिष्टानि पञ्च इति अवान्तरसंख्यानिवेशनिमित्तम् अस्त्येव इति चेत् तत्र वदति तर्हि आकाशस्य पृथङ्निर्देशः अनुपन्नः स्यात् तत्र ये अवशिष्टाः वर्तन्ते तेषां वेदगोष्ठ्यां द्वेषं विधाय अवशिष्टानि पञ्च इति वक्तुं शक्यते किल पञ्चकर्मेन्द्रियाणि पञ्चज्ञानेन्द्रियाणि पञ्चमहाभूतानि तत्र एवं 15 भवन्ति पञ्चतन्मात्राणि पञ्चतन्मात्राणि तर्हि किं भवति तर्हि अनन्तरं किमस्ति प्रकृति महद् अहङ्कार जीवात्मा नहीं अन्यदस्ति किल मनः पञ्चकर्मेन्द्रियाणि पञ्चज्ञानेन्द्रियाणि उक्तानि एकादशं मनः किल मनस्तु नोक्तम् अतः मनः अवशिष्टानि इत्यत्र मनः प्रकृतिः महान् अहङ्कारः जीवात्मा चैतन्य इति वक्तव्यं तथा सत्यपि आकाशस्य पृथङ्निर्देशेन पञ्चभिरारब्ध महाभूतसमूह असिद्धेः इति पञ्चभिरारब्ध महाभूतसमूहः कश्चित् भवता उक्तः किल तथा उक्तश्चेत् आकाशस्य पृथङ्निर्देशः अनुपन्नः आकाशस्य पृथङ्निर्देशः स्वीक्रियते चेत् तर्हि भवद्भिः चतुर्भिः आरब्धसमूहः एव वक्तुं शक्यते भूतविषये अतः पञ्चजना इत्येवं समासः न समाहारविषयः अपि अयं तु दिक्सङ्ख्ये संज्ञायाम् इति सूत्रम् तत्र संज्ञाविषयः अन्यथा पञ्चजना इति लिङ्गव्यत्ययः दिक्सङ्ख्ये संज्ञायाम् इति सूत्रम् तत्र संज्ञायां तावत् संख्या भवति दिक्सङ्ख्ये संज्ञायाम् इति संज्ञाविशेषविषयः अयम् इत्युच्यते संज्ञायां तावत् संख्यावाचिशब्दः प्रयुज्यते तत्र संख्यावाचिशब्दः संज्ञायां प्रयुज्यते इति पञ्च इत्युच्यते किल पञ्चजनानां केचित् अन्यथा लिङ्गव्यत्ययः भविष्यति पूर्वपक्षे तावत् छान्दसा लिङ्गव्यत्ययः उक्तः
पंचजना नाम केचित् सन्ति ते च पंचसंख्यया विशेष्यन्ते पंचजना सप्त सप्तऋषयः इति वत् इत्युक्तम्। पंचजनात् उपसंख्यानम् इति वार्तिकं वर्तते इति वदति। पंचजनात् उपसंख्यानम् के पुनस्ते पंचजनाः इत्यत्र प्राणादयो वाक्यशेषात् प्राणस्य प्राणं चक्षुषश्चक्षुश्रोत्रस्य श्रोत्रम् अन्नस्यान्नं मनसो मनो ये विदुः इति वाक्यशेषात् ब्रह्माश्रयाः प्राणादयः एव पंचजनाः इति विज्ञायन्ते। के ते पंचजनाः इति चेत् प्राणस्य प्राणम् उत चक्षुषश्चक्षुः प्राणः चक्षुः श्रोत्रम् अन्नं मनः इति ब्रह्माश्रिताः प्राणादयः एव पंचजनाः इति प्राणादयः ते पंचजनाः इति वाक्यशेषात् ज्ञायते इत्युक्तम्। माध्यन्तरशाखायाम् इदं वर्तते। अत्र प्रश्नः क्रियते यस्मिन् पंचजनाः इति मन्त्रः शाखाद्वयेपि समानः। यस्मिन् पंचजनाः इति अयं मन्त्रः शाखाद्वयेपि समानः। प्राणस्य प्राणम् इति वाक्यशेषे अन्नस्य इति पाठः अन्नस्यान्नम् इति माध्यन्तरशाखायां वर्तते। माध्यन्तरशाखायाम् अन्नस्यान्नम् इति वर्तते, परन्तु काण्डशाखायाम् अन्नस्य पाठः न विद्यते। तेषां पंचजनाः प्राणादयः इति न शक्यं वक्तुम् इति। अत्रोत्तरं ज्योतिषा एकेषाम् असत्यन्ने तत्र पठितं वा? ज्योतिषा एकेषाम् असति अन्ये सत्यं प्राणस्य प्राणम् उत चक्षुषश्चक्षुः श्रोत्रस्य श्रोत्रम् मनसो ये मनोविदुः इत्यस्ति किल। प्राणस्य प्राणम् इत्यत्र प्राणस्य प्राणः अत्र यः प्राणः वर्तते तस्य अयं प्राणः परमात्मा प्राणः प्राणस्यापि प्राणः इत्यत्र प्राणस्य नियन्ता इत्यर्थः। चक्षुषो नियन्ता इत्यर्थः। चक्षुषः नियन्ता इत्यर्थः। तत्र उच्यते एकेषां काण्वानां पाठे असति अन्ने अन्नस्य पाठे असति अन्ने असति सति असति ज्योतिषा पंचजनाः इन्द्रियाणि इति ज्ञायन्ते। ज्योतिषा नाम पंचजनाः इन्द्रियाणि इति ज्ञायन्ते। पंचजनाः इन्द्रियाणि इति ज्ञायन्ते। कथम् इति चेत् तेषां वाक्यशेषप्रदर्शनार्थः। तेषां वाक्यशेषः माध्यन्तरशाखायाम् अत्र षष्ठ्यन्त ज्योतिषशब्देनेत्यर्थः इति। ज्योतिषा षष्ठ्यन्त ज्योतिषशब्देन इत्युक्तम्। सूत्रे ज्योतिषा इत्यस्य ज्योतिषशब्देन षष्ठ्यन्त ज्योतिषशब्देन इत्यर्थः। कथम् इति चेत् यस्मिन् पंचजनाः इत्यस्मात् पूर्वस्मिन् मन्त्रे तन्देवा ज्योतिषां ज्योतिः आयुर्ध उपासते अमृतम्। तन्देवाः ज्योतिषां ज्योतिः आयुर्ध उपासते अमृतम् इति ज्योतिषां ज्योतिष्वेन ब्रह्मणि अभिधीयमाने ज्योतिषाम् अपि ज्योतिः प्रकाशकम् इति ज्योतिष्वेन परमात्मा अभिहितः। नाम ब्रह्माधीन स्वकार्याणि कानिचित् ज्योतिंषि प्रतिपन्नानि। ब्रह्म कानिचित् ज्योतिंषि कानिचित् ज्योतिंषि ब्रह्माधीन स्वकार्याणि ब्रह्मणा एव एतानि ज्योतिंषि कार्याणि कुर्वन्ति इति ज्ञातम्। तन्देवा ज्योतिषां ज्योतिः इत्युक्तौ ज्योतिषां ज्योतिः इत्युक्तौ ब्रह्माधीनकार्याण्येव सर्वाणि इतराणि ज्योतिंषि इति ज्ञातम्। तानि च विषयाणां प्रकाशकानि इन्द्रियाणि कानि तानि ज्योतिंषि तत्र उक्तानि।
कानि तानि ज्योतिंश उक्तानि चेत् यस्मिन् पञ्चपञ्चजनाः इति अनिर्धारितविशेषनिर्देशेन किम् अवगम्यते विषयाणां प्रकाशकानि इन्द्रियाणि तत्र तं देवा ज्योतिषां ज्योतिः इत्यत्र कानिचित् ज्योतिंषि ब्रह्मादीन स्वकार्याणि इति अवगतम् कानि तानि ज्योतिंषि इति पृष्टे यस्मिन् पञ्चपञ्चजनाः आकाशस्य प्रतिष्ठिताः इति विशेषनिर्देशं विना पंच उक्ता पंच ज्योतिंषि उक्ता पंच उक्तानि अतः तानि विषयप्रकाशकानि इन्द्रियाणि इति लभ्यते प्राणस्य प्राणशब्देन स्पर्शनेन्द्रियम् उच्यते अत्र वायुसम्बन्धित्वात् स्पर्शनेन्द्रियस्य वदामि